ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। ॐ ऐं सरस्वत्यै नमः। ॐ गुं गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। अथ दीपः। ॐ उद्दीप्य स्वजातवेदोपघ्नन्निरतिर्मम पशुगस्य मह्यमावाह जीवनं च दिशो दिश। शुभं करोतु कल्याणम् आरोग्यं धनसम्पदां शत्रुबुद्धिविनाशाय दीपो ज्योतिर्नमोऽस्तु ते। दीपाराधनमुक्तस्तु मुहूर्तोऽस्तु। शुभं करोतु कल्याणम् आरोग्यं धनसम्पदां शत्रुबुद्धिविनाशाय दीपो ज्योतिर्नमोऽस्तु ते। नमः। ओम पवित्र पवित्रो वा सर्वावस्थांगितोपवाय स्मरेत् पुंडरीकाक्षं सवाक्याभ्यन्तरे शुचिः। ओम पुंडरीकाक्ष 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 पुनोतु पुनोतु पुंडरीकाक्ष। सत्प्राणायामः। ओम भूः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यम्। आपो ज्योतिरसोमृतं ब्रह्म भूर्भुवः सुवरोम्। अत संकल्पः। హరి ఓం పూజా సంకల్పము చెప్పబడుతోంది.
అవధానంగా ఆలకించండి. అత సంకల్పః ఓం గోవింద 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 మమోపాత సంస్కృతక్షయ ద్వారా శుభే శోభన ముహూర్తే శ్రీ శివ శివ శంభోరాజ్ఞయ శ్రీ మహావిష్ణోరాజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్ధే శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భారతవర్షే భరతఖండే మేరో దక్షిణ దిగ్భాగే శ్రీశైలस्य ఈశైన్య ప్రదేశే మహానది గోదావరి మధ్య ప్రదేశే శ్రీ వరాహ లక్ష్మీ నృసింహ స్వామి పుణ్యక్షేత్రే సమస్త దేవతా గో బ్రాహ్మణ ఆచార్య హరిహర గురు చరణ సన్నిధౌ అస్మిన్ వర్తమాన వ్యావహారిక చాంద్రమానేన श्री क्रोधिनाम संवत्सरे दक्षिणायने वर्ष ऋतौ भाद्रपद मासे शुक्लकृष्ण पक्षे अमावास्य तिथौ सौम्य वासरे उत्तर नक्षत्रे ब्रह्म योगे चतुष्पाद करणे एवं गुण विशेषण विशिष्टायां पुण्यतिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्य नामधेयस्य भारद्वाज गोत्रोद्भवस्य श्रीमती प्रेमलता शर्मा श्री विवेक भरद्वाज श्री पंडित रघुबीर श्रीमती बसंती देवी नामधेयस्य कौशिक गोत्रोद्भवस्य श्री मंगेराम शर्मा श्रीमती विद्यादेवी नामधेयस्य भरद्वाज गोत्रोद्भवस्य श्री अनंत नारायण नामधेयस्य कश्यप गोत्रोद्भवस्य श्री रामाराव विस्सा प्रगट नामधेयस्य भरद्वाज गोत्रोद्भवस्य श्री राममूर्ति कवि श्रीमती प्रभावती कवि नामधेयस्य शांतिकुल गोत्रोद्भवस्य श्री प्रकाश राव श्रीमती शांतामणि नामधेयस्य अयनकुल गोत्रोद्भवस्य श्री राममोहन राव श्रीमती प्रमीला नामधेयस्य बेलादिकायनाम गोत्रोद्भवस्य श्री पेलप्प नामधेयस्य पसुनूरि गोत्रोद्भवस्य श्री राजन्न श्रीमती जयप्रद चंदा नामधेयस्य पैडपाल गोत्रोद्भवस्य श्री चीकटि लक्ष्मण राव नामधेयस्य सिनिसेट्ल गोत्रोद्भवस्य श्री गोपाल कृष्ण राव नामधेयस्य अचंद्र गोत्रोद्भवस्य श्री दासरी रामయ్య श्रीमती लक्ष्मम्म श्री दासरी राघवయ్య श्रीमती रागम्म नामधेयस्य पालपल्ली गोत्रोद्भवस्य श्री कोकोलु पापయ్య श्रीमती सुब्बम्म श्री वंटेरु सुब्बయ్య श्री श्रीमती लक्ष्मम्म श्री वंटेरु राधाकृष्णయ్య श्रीमती सरस्वतम्म नामधेयस्य अमुक गोत्रोद्भवस्य श्री तनिकोंड वरदराजुलु श्रीमती लक्ष्मम्म श्री तनिकोंड कृष्णमूर्ति श्रीमती वेंकट लक्ष्मम्म नामधेयस्य धर्मनोल्ल गोत्रोद्भवस्य श्री श्रीनिवासराव नामधेयस्य पराशर गोत्रोद्भवस्य श्री बंडारु पूर्णेश्वरराव श्रीमती कमला नामधेयस्य सुप्रदिष्ट गोत्रोद्भवस्य श्री कोयिलाड आदिनारायण नामधेयस्य पांचजन्य नामधेयस्य श्री सूर्य अप्पाराव श्रीमती अच्चय्यम्म नामधेयस्य कौंडुन्य गोत्रोद्भवस्य श्री गोपराजु जानकी राम आंजनेय मूर्ति श्रीमती सीतादेवी नामधेयस्य भारद्वाज गोत्रोद्भवस्य श्री वराहगिरि वेंकट कृष्णाराव नामधेयस्य पमिडिचुक्कल गोत्रोद्भवस्य श्री वेंकट सुब्बయ్య श्री लिंगराव श्री चंद्रशेखर नामधेयस्य
विपर्लगोत्रोद्भवस्य श्री वेंकटरामय्य नामधेयस्य विपर्लगोत्रोद्भवस्य श्री वीर आंजनेय प्रसाद श्रीमती हनुमायम्म नामधेयस्य राचनोल्लगोत्रोद्भवस्य श्री शिवरामकृष्णय्य नामधेयस्य कल्लेपल्लगोत्रोद्भवस्य श्री सुब्बाराव श्रीमती संपूर्णम्म नामधेयस्य ओगुनोल्ल गोत्रोद्भवस्य श्री वेंकटेश्वरराव श्रीमती शैल पर्वत वर्धनम्म नामधेयस्य చెరుకునోళ్ళ గోత్రోద్భవस्य శ్రీ వీరయ్య నామధేయस्य పమిడిపాళ్ళ గోత్రోద్భవस्य శ్రీ వెంకటేశ్వర్లు నామధేయस्य వాల్మీకి గోత్రోద్భవस्य శ్రీ ప్రసాదరావు నామధేయस्य చెరుకునోళ్ళ గోత్రోద్భవस्य శ్రీ వెంకటరామయ్య శ్రీమతి నాగరాజకుమారి నామధేయस्य గౌతమ గోత్రోద్భవस्य శ్రీ లక్ష్మీ నరసం नामधेयस्य पेन्लिकुल नाम गोत्रोद्भवस्य श्री राम मोहन गुप्ता श्री संजीव शेट्टी पुन्नट्टूर नामधेयस्य पुनगशील गोत्रोद्भवस्य श्रीमती मंगा कोत्तूर श्री गोविंदराज चेट्टी कोत्तूर नामधेयस्य भरद्वाज गोत्रोद्भवस्य श्री नागेश्वर प्रसाद नामधेयस्य हरित गोत्रोद्भवस्य श्री केवी रामाराव नामधेयस्य दोसपल्ल गोत्रोद्भवस्य श्री श्रीमन्नारायण श्रीमती इंद्रा कमल नामधेयस्य दोसपल्ल गोत्रोद्भवस्य श्री शेषय्य नामधेयस्य विपर्ल गोत्रोद्भवस्य श्री सांबशिवराव नामधेयस्य ताटिपल्ल गोत्रोद्भवस्य श्री रामकोटेश्वरराव नामधेयस्य पमिडिचुक्कल गोत्रोद्भवस्य श्री वीरब्रह्मं नामधेयस्य नेरट्ल गोत्रोद्भवस्य श्रीमती अनुसूया देवी नामधेयस्य वहिनुट्ल गोत्रोद्भवस्य श्री वीरय्य नामधेयस्य मार्कंडेय गोत्रोद्भवस्य पसुपुल नारायणराव नामधेयस्य नेल्लट्ल गोत्रोद्भवस्य नेल्लट्ल वेंकटेश्वर्लु नामधेयस्य भरद्वाज गोत्रोद्भवस्य श्री सूर्यनारायण सोमयाजुलु श्रीमती शुभलक्ष्मी श्री सुब्रह्मण्य लक्ष्मी नरसिंहं नामधेयस्य आत्रेय गोत्रोद्भवस्य श्री लक्ष्मी नरसिंहं श्रीमती काशी अन्नपूर्णा श्री वेंकट सत्य सूर्य सुब्रह्मण्य अप्पल नरसिंहं नामधेयस्य उत्सगोत्रोद्भवस्य श्रीमती शुभलक्ष्मी नामधेयस्य कौंडिन्य गोत्रोद्भवस्य श्री वेंकट सत्य सूर्य सुब्रह्मण्यं श्रीमती पेरी सोधम्मा नामधेयस्य आत्रेय गोत्रोद्भवस्य श्री नोकल कामेश्वर शर्मा श्रीमती नोकल नागलक्ष्मी नामधेयस्य कौशिक गोत्रोद्भवस्य श्री उपाध्याय नरसिंहं श्रीमती चंद्रमती नामधेयस्य आत्रेय नाम गोत्रोद्भवस्य श्रीमती विशालाक्षी नामधेयस्य कौंडिन्य गोत्रोद्भवस्य श्री वेंकट सुरेश श्रीमती अन्नपूर्णम्मा श्री कृष्णमूर्ति नामधेयस्य विष्णु गोत्रोद्भवस्य श्री मन्नार बालकृष्ण नायडू धनलक्ष्मी नामधेयस्य विष्णु गोत्रोद्भवस्य श्री सुमेध मन्नार नामधेयस्य पैडपाल गोत्रोद्भवस्य श्री जालुमूरी भास्कर राव नामधेयस्य धनंजय गोत्रोद्भवस्य श्री चिंतलपाटी सूर्य नारायण राजु नामधेयस्य नेपाल गोत्रोद्भवस्य श्री लक्ष्मण राव नामधेयस्य भरद्वाज गोत्रोद्भवस्य श्री शिवरामकृष्णन नामधेयस्य श्रीवत्स गोत्रोद्भवस्य श्री सीतारामन नामधेयस्य यशव गोत्रोद्भवस्य श्री धीरेन्द्र प्रसाद सक्सेना श्रीमती तिले सक्सेना नामधेयस्य कश्यप गोत्रोद्भवस्य श्रीमती स्वर्णकांता चावला श्री द्वारकानाथ चावला
श्रीमती शांति देवी चावला, श्री कल्याण दास चावला, श्री चंद्रभान चावला नामधेयस्य भरद्वाज गोत्रोद्भवस्य श्री कोल्लूर कृष्णमूर्ति, श्रीमती कोल्लूर राज्यलक्ष्मी नामधेयस्य अमुक गोत्रोद्भवस्य श्रीमती नौडूर अप्पल नरसम्म नामधेयस्य कश्यप गोत्रोद्भवस्य मणुकूर विजय भास्कर राव नामधेयस्य भरद्वाज गोत्रोद्भवस्य श्री दामर्ल वीर प्रताप नामधेयस्य विश्वामित्र गोत्रोद्भवस्य श्री शेषमणि नामधेयस्य कौंडिन्य गोत्रोद्भवस्य श्री कोंडराजु नामधेयस्य मृगशील गोत्रोद्भवस्य श्री चक्का बाल चेन्नय्य नामधेयस्य कौंडिन्य गोत्रोद्भवस्य श्री लक्ष्मी नरसिंहराव नामधेयस्य पराशर गोत्रोद्भवस्य श्री वेणु नारायणराव श्री वेणु वीर वेंकटेश नामधेयस्य अमुक गोत्रोद्भवस्य श्रीमन्ताहु पितुः यथा नामधेयस्य कश्यप गोत्रोद्भवस्य काजी नाम कश्यप गोत्रोद्भवस्य निकाजी नामधेयस्य रेचर्ल गोत्रोद्भवस्य श्री कुंटमुक्कल वीरराघवलु श्री कुंटमुक्कल विजयलक्ष्मी नामधेयस्य चट्ल गोत्रोद्भवस्य श्री दारपुरेड्डी भास्कर राव वेंकटरत्नम श्री शेषय्य नामधेयस्य सर्वगोत्रोद्भवानाम्. Please listen carefully. The sankalpa, general sankalpa you have done so far. Now will be the sankalpa for the pitrus. अद्य मम पितृभ्यः पूर्वजानाञ्च प्रति आदरपूर्वकम् अनंत श्रद्धया अनंत प्रेम्णा अनंत समर्पण भावेन च एतां पूजां करिष्यामहे येन तेषाम् आत्मशान्तिम् आत्मसुखम् प्राप्त्यर्थम् आत्मकल्याणं सिद्ध्यर्थम् अस्मत् पितॄणाम् उन्नत पुण्यलोक अवाप्त्यर्थम् सद्गतिम् मोक्षं च प्राप्त्यर्थम् अनेन पूजा वेद समर्पणेन तानां पितॄणाम् आशीर्वादं प्राप्तुं संकल्पं करिष्यामहे. And also a sankalpa for all of us to continue this. Apicha asmakam kshema stairya vijaya abhaya ayurarogya aishwarya abhiruddhyartham dharmartha kama moksha chaturvidha purushartha siddhyartham pratibandharahita atma prabodha siddhyartham Shri Guru Prasada siddhyartham cha asmakam shraddha vishwasa विनय विधेयता भक्ति ज्ञान वैराग्य कृतज्ञता पूर्वक कैवल्य प्राप्त्यर्थम निष्काम कर्मयोग सिद्ध्यर्थम निखिल प्रजानाम अंतःकरण शुद्ध्यर्थम विश्व कल्याणार्थम नानाविध सौभाग्य सिद्ध्यर्थम अस्माकं वंशानां दैव प्रीत्यर्थम अस्माकं सर्वेषां बुद्धीनां धर्मकार्ये निमग्नार्थं नूतन चिन्मय आश्रम ग्रामीण केंद्र निर्माणार्थं विकसनार्थं सनातन धर्म उद्धरणार्थं वेद संप्रदाय अभिवृद्ध्यर्थं श्री चिन्मय सद्गुरुदेवानां पादारविन्दयोः भक्तिं प्राप्त्यर्थं उद्दिश्य संभवद्भिः द्रव्यैः संभवद्भिः उपचारैः संभविता नियमेन संभविता प्रकारेण यावत् शक्ति ध्यान आवाहनादि षोडशोपचार पूजां करिष्यामहे. आदौ निर्विघ्नेन परिसमाप्त्यर्थं श्री विघ्नेश्वरं ध्यायामि तदङ्गत्वेन कलशाराधनं करिष्ये तदनन्तरं वेद समर्पणं करिष्यामहे.
गंगे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुर्वन्तु सर्वान् अमृतं भवतु। सर्वान् जनान् च सम्प्रोक्ष्य ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद शृण्वन्नोतिभिः सेदसादनम् ॐ श्रीमहागणपतये नमः। मुखस्य कदन्तस्य कपिलो गजकर्णिकालम्बोदरस्य विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्ष फालचन्द्रो गजानन वक्रतुण्ड शूर्पकर्ण हेरम्भास्कन्दपूर्वजः ॐ श्री सिद्धिविनायक स्वामिने नमः। ज्ञान भक्ति सेवामय चिन्मय नित्य शुद्ध गुरु विमुक्त चिन्मय महासमाधौ संस्थित चिन्मय भक्तिरस्तु न स्वैहे चिन्मय चिन्मय गुरवे नमो नमः। चिन्मय गुरवे नमो नमः। सद्गुरु अनुज्ञां प्राप्य ॐ श्री वेदपुरुषाय नमः। स्थापयामि पूजयामि आवाहयामि। ओम श्री वेद पुरुषाय नमः। सर्वं समर्पयामि। अदयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि शुद्धोदकेन स्नपयामि शान्तं शुद्धाचमनीयं समर्पयामि प्रयुग्मं समर्पयामि यज्ञोपवीतं धारयामि हरिद्रा कुङ्कुम समर्पयामि अक्षतैः पूजयामि
आत्मग्रहोद्भूतो गन्धाढ्यो गन्ध उत्तमः आग्रेयस्तर्वदेवानां रूपोऽयं प्रतिगृह्यताम् कुसुमाघ्रापयामि ॐ त्रिवेदपुरुषाय नमः साक्षात् दीपं सन्दर्शयामि उपदीपान्तरं शुद्ध आचमनीयं समर्पयामि ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् इति निवेदनं कृत्वा अथ नीराजनम् ॐ न तत्सूर्यो भाति न चन्द्रतारकम् नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वम् तस्य भासा सर्वमिदं विभाति हर हर नमः पार्वती पतये हर हर महादेव शंभो शंकर मंत्र पुष्पम ओम त्रिवेद पुरुषाय नमः मंत्र पुष्पान् समर्पयामि आत्म प्रदक्षिण नमस्काराः समर्पयामि साष्टांग नमस्कारान् करोमि साष्टांग नमस्कारान् कृत्वा वेद समर्पणम्
करिष्ये। This world, the best puja and samarpana can always be done when our Pitrus are alive by serving them till the end, by taking care of them a little bit of so much that they have done to us. Apart from it, once they have left this world, they take another form, and it is possible now they are living in any of the Unnatalokas or have taken any other Janmas also, without going into all the where what can we do after they have left this body also. We always feel grateful, and at least a few days in a year, we love to remember their contribution. It is their body which is what I am living in. Also, the culture, heritage, what to say of lots of knowledge and wealth that they have bequeathed to us. And therefore, we pray to the Parama Purusha, that hey Parama Purusha, with this offering that is being done. This offering of Veda Mantra Parayana, especially the Kathopanishad, whatever in the time that we have, these are prescribed by the Vedas themselves directly, instructing that we should also offer this apart from puja, tarpana, etc. Now we start the Shanti mantras from all the 4 padas of the Vedas, 1 each. Om apyayantu mamangani वाक्प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदम् माहं ब्रह्म निराकुर्याम् मा ब्रह्म निराकरोत् अनिराकरणमस्तु निराकरणं मे अस्तु तदात्मनि निरतेय उपनिषत्सु धर्माः ते मयि सन्तु ओम शांति शांति शांति। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यंकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम
पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। ओम वाङ् मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविर्म एधि वेदस्य महाणि स्तः कृतं मे मा प्रहासीरणेनाधीतेन होरात्रान् सन्दधामि व्रतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् अवतु वक्तारम्। ओम शांति शांति शांति। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै तं तदेवात्मबुद्धिं प्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये। ओम शांति शांति शांति। ओम भद्रं नो अपिवातयं मनः। ओम शांति शांति शांति। अथ कृष्ण यजुर्वेदीय पाठकोपनिषत्। ओम नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। अथ शांति पाठः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। अथ प्रथमोऽध्यायः अथ प्रथमा वल्ली। ओम उषण्भवै वाजश्रवसः सर्ववेदसंददौ तस्य नचिकेता नाम पुत्र आसन् अगुंहः कुमारगुं सन्तं दक्षिणासु नीयमानासु श्रद्धा विवेश सोमन्यत शीतोदगा जग्धतृणा दुग्धदोहानिरीन्द्रियाः अनन्दानामते लोकाः तान् स गच्छति ता दधत्। सहोवाच पितरं तत् कस्मै मां दास्यसीति द्वितीयं तृतीयं तगुंहोवाच मृत्यवे त्वा ददामीति। बहूनामेमि प्रथमो बहूनामेमि मध्यमः युगुंस्विद्यमस्य कर्तव्यं यन्मयाद्य करिष्यति अनुपश्य यथा पूर्वे प्रतिपश्य तथा परे सस्यमिव मत्यः पच्यते तस्यमिवाजायते पुनः। वैश्वानर प्राविशत् अदितिर्ब्राह्मणो गृहान् तस्यैतागुं शान्तिं कुर्वन्ति हरवैवस्वतोदकम्। आशा प्रतीक्षे संगतगुं सुमृताञ्च इष्टापूर्ते पुत्रपशुगुंश्च सर्वाम् एतद्बृङ्क्ते पुरुषस्याल्पमेधसः यस्यार्नश्नन् वसति ब्राह्मणो गृहे। तिस्रो रात्रि यदवात्स्ये गृहे मे अनश्नन् ब्राह्मन् अदितिर्मनमस्यः नमस्तेस्तु ब्रह्मन् स्वस्ति मे अस्तु तस्मात् प्रतित्रीन् वरान् वृणीष्व।
शान्तसङ्कल्पः सुमना यथा स्यात् वीतमन्युर्गौतमो माभिमृत्यो तत्प्रसृष्टं माभिवदे प्रतीत एतत्त्रयाणां प्रथमं वरं वृणे यथा पुरस्ताद् भविता प्रतीत औद्दालकीरारुनिर्मत्प्रसृष्टः सुखगुं रात्रि शयता वीतमन्युः त्वां ददृशवान् मृत्युमुखात् प्रमुक्तम् स्वर्गे लोके न भयं किञ्चनास्ति न तत्त्वं न जरयाभिभेति उभे तीर्त्वा शनाया पिपासे शोकातिगो मोदते स्वर्गलोके ततोमग्निगुं स्वर्गमध्ये मृत्यो प्रब्रूहितगुं श्रद्दधानाय मह्यं स्वर्गलोका अमृतत्वं भजन्त एतद्वितीयेन प्रणेवरेण ते ब्रवीमि तदु मे निबोध स्वर्ग्यमग्निं नचिकेतः प्रजानन् अनन्तलोकाप्तिमथो प्रतिष्ठां विद्धि त्वमेतं निहितं गुहायाम् लोकादिमग्निं तमुवाच तस्मै या इष्टका यावतीर्वा यथा वा स चापि तत्प्रत्यवध्यत्यतोक्तम् अथास्य मृत्युः पुनरेवाह तुष्टः तमब्रवीद्रियमाणो महात्मा वरं त्वेहाद्य ददामि भूयः तवैव नाम्ना भवितायमग्निः शृङ्कां चेन्माम् अनेकरूपां गृहाण ऋणाचिकेतस्त्रिभिरेत्य सन्धिं त्रिकर्म कृत्तिरतिजन्म मृत्यु ब्रह्मजज्ञं देवमीड्यं विदित्वा निचाये मागुं शान्तिमत्यन्तमेति नाचिकेतस्त्रयमेतद्विदित्वा य एवं विद्वान् पुंश्चिनुते नाचिकेतं समृत्युपाशान् पुरतः प्रणोद्य शोकातिगो बोधते स्वर्गलोके एष तेऽग्निर्नचिकेतः स्वर्ग्यो इयमब्रुणीथा द्वितीयेन वरेण एतमग्निं तवैव प्रवक्ष्यन्ति जनासः तृतीयं वरं नचिकेतो वृणीष्व येयं प्रेते विचिकित्सा मनुष्ये अस्तीत्येके नायमस्तीति चैके एतद्विद्यामनुशिष्टास्त्वयाहं वराणामेष वरस्तृतीयः देवैरत्रापि विचिकित्सितं पुरा न हि सुविज्ञेयमनुरेष धर्म अन्यं वरं नचिकेतो वृणीष्व मामोपरोत्सीरिति मा सृजैन देवैरत्रापि विचिकित्सितं किल पञ्चमृत्यो यन्न सुविज्ञेयमात्थ वक्ता चास्य त्वादृगण्यो न लभ्यो नान्यो वरस्तुल्य एतस्य कश्चित् शतायुष पुत्र पौत्रान् वृणीष्व बहून् पुत्रान् हस्ति हिरण्यमश्वान् भूमेर्महदायतनं वृणीष्व स्वयं च जीव शरदो यावतीच्छसि एतत्तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकाञ्च महाभूमौ नचिकेतस्त्वमेधि कामानां त्वा कामभाजं करोमि ये ये कामा दुर्लभामर्त्यलोके सर्वान् कामागुंश्छन्दतः प्रार्थयस्व इमा रामा सरता ससूर्या न हीदृशा लम्भनीया मनुष्यैः आभिर्मत्प्रत्ताभिः परिचारयस्व नचिकेतो मरणं मानुप्राक्षीः वो भावामर्त्यस्य यदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वं जीवितमल्पमेव तवैव वाहास्तवनुत्यगीते न वित्तेन तर्पणीयो मनुष्यो लक्ष्यामहे वित्तमद्राक्ष्म चेत्त्वा जीविष्यामो यावदीशिष्यसि त्वं वरस्तु मे वरणीयः स एव अजीर्यताममृतानामुपेत्य जीर्यन्मर्त्यः तत्पदस्थः प्रजानन् अभिध्यायन् वर्णरति प्रमोदान् अतिदीर्घे जीविते को रमेत यस्मिन्निदं विचिकित्सन्ति मृत्यो यत्साम्पराये महति ब्रूहि नस्तत् योऽयं वरो गूढमनुप्रविष्टो नान्यं तस्मान्नचिकेता वृणीते इति काटकोपनिषदि प्रथमाध्याये प्रथमा वल्ली
काठकोपनिषदि प्रथमाध्याये द्वितीया वल्ली अन्यच्छ्रेयोऽन्यदुतैव प्रेयस्ते उभे नानार्थे पुरुषगुंसिनीतः तयोः श्रेय आददानस्य साधु भवति हीयतेऽर्ताद्य उप्रेयो वृणीते प्रेयश्च मनुष्यमेतः तौ संतरीत्य विविनक्ति धीरः श्रेयो हि धीरोऽभिप्रेयसो वृणीते प्रेयो मन्दो योगक्षेमाद् वृणीते तत्त्वं प्रियान् प्रियरूपागुंश्च कामान् अविध्यायन्नचिकेतोऽप्यस्राक्षीः नैतागुं शृङ्कां वित्तं मयीमवाप्तो यस्या मज्जन्ति बहवो मनुष्याः पुरमेते विपरीते विशूचि अविद्याया च विद्येति ज्ञाता विद्याभीप्सिनं नचिकेतसं मन्ये नत्वा कामा बहवो लोलुपन्त विद्यायामन्तरे वर्तमानाः स्वयं धीता पण्डितं मन्यमाना तन्द्रम्यमाणा पर्यन्ति मूढा अन्धेनैव नीयमाना यथान्धाः साम्पराय प्रतिभाति बालं प्रमाद्यन्तं वित्तमोहेन मूढम् अयं लोको नास्ति पर इति मानि पुनः पुनर्वशमापद्यते मे श्रवणायापि बहुभिर्यो न लभ्यः शृण्वन्तोऽपि बहवोऽयं न विद्युः आश्चर्यो वक्ता कुशलोऽस्य लब्धा आश्चर्यो ज्ञाता कुशलानुशिष्टः नरेणावरेण प्रोक्त एष सुविज्ञेयो बहुधा चिन्त्यमानः अनन्यप्रोक्ते गतिरत्र नास्ति अनीयान् ह्यतर्क्यमनुप्रमाणात् ईशातर्केन मतिरापनेय प्रोक्तान्यनेनैव सुज्ञानाय प्रेष्ठ यां त्वमापःसकृद्बतासि त्वादृङ्नो भूयान्नचिकेतः पृष्टा जानाम्यहगुंशेव धीरित्य नित्यं न ह्यद्ध्रुवै प्राप्यते हि ध्रुवं तत् ततो मया नाचिकेतश्चितोऽग्निः अनित्ये द्रव्यैः प्राप्तवानस्मि नित्यम् कामस्याप्तिं जगतः प्रतिष्ठां क्रतोरानन्त्यमभ्यस्य पारम् स्तोममहद्दुरगायं प्रतिष्ठां दृष्ट्वा धृत्या धीरो नचिकेतोऽत्यस्राक्षीः तं दुर्दर्शं मूढमनुप्रविष्टं गुहाहितं गह्वरेष्ठं पुराणम् अध्यात्मयोगाधिगम्येन गमेन देवं मत्वा धीरो हर्षशोकौ जहाति एतत् श्रुत्वा सम्परिगृह्य मत्यः प्रवृह्य धर्म्यमनुमेतमाप्य समोदते मोदनीयगुं हि लब्ध्वा विवृतगुं सद्म नचिकेतसं मन्ये अन्यत्र धर्मात् अन्यत्रास्मात् कृतात् अन्यत्र भूताच्च भव्याच्च यत्तत् पश्यसि तद्वद सर्वे वेदा यत्पदमामनन्ति तपागुंसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदगुं संग्रहेण ब्रवीमि ॐ इत्येतत् एतद्धेवाक्षरं ब्रह्म एतद्धेवाक्षरं परम् एतद्धेवाक्षरं ज्ञात्वा यो यदिच्छसि तस्य तत् एतदालम्बरगुं श्रेष्ठम् एतदालम्बनं परम् एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते न जायते म्रियते वा विपश्चित् नायं कुतश्चिन्न बभूव कश्चित् अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे हन्ता चेन्मन्यते हन्तगुम् अतश्चेन्मन्यते हतम् उभौ तौ न विजानीतः नायगुं हन्ति न हन्यते नोरणीयान् महतो महीयान्
आत्मास्य जन्तोर्निहितो गुहायां तमक्रतुः पश्यति वीतशोकः धातु प्रसादान् महिमानमात्मनः आसीनो दूरं व्रजति शयानो याति सर्वतः हस्तं मदामदं देवं मदन्यो ज्ञातुमर्हति अशरीरगुं शरीरेषु अनवस्त्वेष्वस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति अयमात्मा प्रवचनेन लभ्यः न मेधया न बहुना श्रुतेन यमेवैष वृणुते तेन लभ्यः तस्यैष आत्मा विमुते तनूगुं स्वाम् नाविरितो दुश्चरितात् नाशान्तो नासमाहितः नाशान्तमानसो वापि प्रज्ञानेनैव माप्नुयात् यस्य ब्रह्म च क्षत्रं च उभे भवत ओदनः मृत्युर्यस्योपसेचनं कयित्था वेद यत्र सः इति काटकोपनिषदि प्रथमाध्याये द्वितीया वल्ली काटकोपनिषदि प्रथमाध्याये तृतीया वल्ली संतिवन्तौ तु कृतस्य मोके गुहां प्रविष्टौ परमे परार्थे छाया तपो ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च त्रिणवाचिकेतः यस्येतुरीजानानाम् अक्षरं ब्रह्म यत्परम् अभयं तितीर्षितापारं नाचिकेतगुं शकेमहि आत्मानं रथिनं विद्धि शरीरगुं रथमेव तु बुद्धिं तु सारथं विद्धि मनः प्रग्रहमेव च इन्द्रियाणि हयानाहुः विषयागुंस्तेषु गोचरान् आत्मेन्द्रियमनोयुक्तं भोक्तेत्याहुर्मणीषिणः यस्त्वविज्ञानवान् भवति अयुक्तेन मनसा सदा तस्येन्द्रियाण्यवश्यानि दृष्टाश्वा इव सारथे यस्तु विज्ञानवान् भवति युक्तेन मनसा सदा तस्येन्द्रियाणि वश्यानि सदश्वा इव सारथे यस्त्वविज्ञानवान् भवति अमनस्कः सदा शुचिः न स तत्पदमाप्नोति संसारं छाधिगच्छति यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः स तु तत्पदमाप्नोति यस्मात् भूयो न जायते विज्ञानसारथिर्यस्तु मनः प्रग्रहवान्नरः सोऽध्वरः पारमाप्नोति तद्विष्णोः परमं पदम् इन्द्रियेभ्यः परा ह्यर्था अर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिः बुद्धेरात्मा महान् परः महतः परमव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषान्न परः किञ्चित् सा काष्ठा सा परा गतिः एष सर्वेषु भूतेषु गूढोत्मानः प्रकाशते दृश्यते त्वग्रया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः यच्चेद्वाङ्मनसि प्राज्ञस्तद्यच्चेज्ञान आत्मनि ज्ञानमात्मनि महती नियच्चेतद्यच्चेच्छान्त आत्मनि उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत सुरस्य धारा निशिता दुरत्यया दुर्गं पतस्तत्कवयो वदन्ति शब्दमस्पर्शमरूपमव्ययम् तथा रसं नित्यमगन्धवच्चयत् अनाद्यनन्तं महतः परं ध्रुवं निचायत्तन्मृत्युमुखात् प्रमुच्यते नाचिकेतमुपाख्यानं मृत्युप्रोक्तगुं सनातनम् उक्त्वा श्रुत्वा च मेधावी ब्रह्मलोके महीयते य इमं परमं गुह्यं श्रावयेद् ब्रह्म संसदि प्रयतः श्राद्धकाले वा तदान्त्याय कल्पते तदानन्त्याय कल्पत इति काटकोपनिषदि प्रथमाध्याये तृतीया वल्ली समाप्ता।
अथ द्वितीयाध्याये प्रथमावल्ली परांशिखानि वितुनत् स्वयंभूः तस्मात् परां पश्यति नान्तरात्मा कश्चित् धीर प्रत्यगात्मानमैक्षत् आवृत्तचक्षुर्वमुतत्वमिच्छन् राचकः काममनुनयन्ति बालास्ते मृत्योर्यन्ति विततस्य पाशम् अत धीरा अमृतत्वं विदित्वा ध्रुवमध्रुवेष्विह न प्रार्थयन्ते येन रूपं रसं गन्धं शब्दान् स्पर्शागुंशमैथुनान् एतेनैव विजानाति किमत्र परिशिष्यते एतद्वै तत् स्वप्नानन्तं जागरितान्तं चोभौ येनानुपश्यति महान्तं विभुमात्मानं मत्वा धीरो न शोचति य इमं मदवदं वेद आत्मानं जीवमन्तिकात् ईशानं भूतभव्यस्य न ततो विजुगुप्सते एतद्वै तत् यः पूर्वं तपसो जातमद्य पूर्वमजायत गुहां प्रविश्य तिष्ठन्तं यो भूतेभिर्व्यपश्यत् एतद्वै तत् या प्राणेन सम्भवति अदितिर्देवतामयी गुहां प्रविश्य तिष्ठन्ति या भूतेभिर्व्यजायत एतद्वै तत् अरण्योर्निहितो जातवेदाः गर्भ इव सुभृतो गर्भिणीभिः दिवो दिव ईभ्यो जागृवद्भिः हविष्मद्भिर्मनुष्येभिरग्निः एतद्वै तत् यतश्चोदेति सूर्यः अस्तं यत्र च गच्छति तं देवा सर्वे अर्पिताः तदु नाप्येति कश्चन एतद्वै तत् यदेवेह तदुमुत्र यदमुत्र तदन्विह मृत्योः स मृत्युमाप्नोति यज्ञानेव पश्यति मनसैवेदमाप्तव्यं नेहनानास्ति किञ्चन मृत्योः स मृत्युमागच्छति यज्ञानेव पश्यति अंगुष्ठमात्र पुरुषो मध्य आत्मनि तिष्ठति ईशानं भूतभव्यस्य न ततो विजुगुप्सते एतद्वै तत् अंगुष्ठमात्र पुरुषो ज्योतिरिवाधूमकः ईशानो भूतभव्यस्य स एवाद्य स उष्वः एतद्वै तत् यथोदकं दुर्गे वृष्टं पर्वतेषु विधावति एवं धर्मान् पृथक् पश्यन् तानेवानुविधावति यथोदकं शुद्धे शुद्धम् आसिक्तं तादृगेव भवति एवं मुनेर्विजानत आत्मा भवति गौतम पाठकोपनिषदि द्वितीयाध्याये प्रथमावल्ली समाप्ता द्वितीयाध्याये द्वितीयावल्ली पुरमेकाशतद्वारमदस्या वक्रचेतसः अनुष्ठाय न शोचति विमुक्तश्च विमुच्यते एतद्वै तत् अगुंसशुचिसद्वसुरन्तरिक्षसद्भोता वेदि सदतिर्दुरोणसत् वृषद्वरसद्भृतसद्व्योमसदब्जा गोजारुतजा अद्रिजारुतं बृहत् ऊर्ध्वं प्राणमुन्नयत्यपानं प्रत्यगस्यति मध्ये वामनमासीनं विश्वे देवा उपासते अस्य विश्रामसमानस्य शरीरस्थस्य देहिनः देहादिविमुच्यमानस्य किमत्र परिशिष्यते एतद्वै तत् न प्राणेन नापानेन मर्त्यो जीवति कश्चन इतरेण तु जीवन्ति यस्मिन्नेतावुपाश्रितौ हन्तत इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनं यथा च मरणं प्राप्य आत्मा भवति गौतम योनिमन्ये प्रपद्यन्ते शरीरत्वाय देहिनः स्थाणुमन्येऽनुसंयन्ति यथा कर्म यथा श्रुतम् य एषु सुप्तेषु जागर्ति कामं कामं पुरुषो निर्मिमाणः तदेव शुक्रं तद्ब्रह्म तदेवामृतमश्नुते
तस्मिन् लोकाश्रिताः सर्वे तदु नात्येति कश्चन एतद्वै तत् अग्निर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च वायुर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च सूर्यो यथा सर्वलोकस्य चक्षुः न लिप्यते चाक्षुषैर्बाह्यदोषैः एकस्तथा सर्वभूतान्तरात्मा न लिप्यते लोकदुःखेन बाह्यः एको वशी सर्वभूतान्तरात्मा एकं रूपं बहुधा यः करोति तमात्मस्थं येन पश्यन्ति धीराः तेषां सुखं शाश्वतं नेतरेषाम् नित्यो नित्यानां चेतनश्चेतनानाम् एको बहूनां यो विदधाति कामान् तमात्मस्थं येन पश्यन्ति धीराः तेषां शान्तिः शाश्वती नेतरेषाम् तदेतदिति मन्यन्ते अनिर्देश्यं परमं सुखं कथं नु त्वद्विजानीयां किमु भाति विभाति वा न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति इति काटकोपनिषदि द्वितीयाध्याये द्वितीया वल्ली समाप्ता अथ तृतीया वल्ली ऊर्ध्वमूलो वाक्षात् एषोऽश्वत्थः सनातनः तदेव शुक्रं तद्ब्रह्म तदेवामृतमच्युते तस्मिन् लोकाश्रिताः सर्वे तदु नात्येति कश्चन एतद्वै तत् यदिदं किञ्च जगत् सर्वं प्राण एजति निःसृतं महद्भयं वज्रमुद्यतं य एतद् विद्रुममृतास्ते भवन्ति भयादस्याग्निस्तपति भयात् तपति सूर्यः भयादिन्द्रश्च वायुश्च मृत्युर्धावति पञ्चमः न चेदशकद्भोद्धुं प्राक्शरीरस्य विस्रसः ततः सर्गेषु लोकेषु शरीरत्वाय कल्पते यथा दर्शे तथात्मनि यथा स्वप्ने तथा पितृलोके यथाप्सुपरीव दुदृशे तथा गन्धर्वलोके छाया तपयोरिव ब्रह्मलोके इन्द्रियाणां पृथग्भावात् उदयास्तमयो च यत् पृथगुत्पद्यमानानां मत्वा धीरो न शोचति इन्द्रियेभ्यः परं मनो मनसः सत्त्वमुत्तमम् सत्त्वादिति महानात्मा महतो व्यक्तमुत्तमम् अव्यक्तात् परः पुरुषो व्यापको लिङ्ग एव च यं ज्ञात्वा मुच्यते जन्तुः अमृतत्वं च गच्छति सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनं हृदा मनीषा मनसाधिक्लुप्तः य एतद्विद्रुममृतास्ते भवन्ति यदा पञ्चावतिष्ठन्ते ज्ञानानि मनसा सह बुद्धिश्च न विचेष्टति तामाहुः परमां गतिम् तां योगिमिति मन्यन्ते स्थिरामिन्द्रियधारणाम् अप्रमत्तस्तदा भवति योगो हि प्रभवाप्ययौ नैव वाचा न मनसा प्राप्तुं शक्यो न चक्षुषा अस्तीति ब्रुवतोऽन्यत्र कथं तदुपलभ्यते अस्तीत्येवोपलब्धव्यः तत्त्वभावेन चोभयोः अस्तीत्येवोपलब्धस्य तत्त्वभावः प्रसीदति यदा सर्वे प्रमुच्यन्ते कामा येस्य हृदि श्रुताः अथ मर्त्योऽमृतो भवति अत्र ब्रह्म समुष्णुते यदा सर्वे प्रभिद्यन्ते हृदयस्येह ग्रन्थयः अथ मर्त्योऽमृतो भवति
एतावध्यनुशासनम् कथञ्चैका च हृदयस्य नाड्यः तासां मूर्धानामभिनिःसृतैक अयोर्ध्वमायानमृतत्वमेति विश्वङ्गन्या उत्क्रमणे भवन्ति अङ्गुष्टमात्रपुरुषोऽन्तरात्मा सदा जनानां हृदये सन्निविष्टः तं स्वाच्चरीरात् प्रमुखेन मुञ्जात् विवेशिकां धैर्येण तं विद्याच्छुक्रममृतमिति मृत्युप्रोक्तां नचिकेतोऽथ लब्ध्वा विद्यामेतां योगविधिं च कृत्स्नम् ब्रह्म प्राप्तो विरजो विमुक्त्युः अन्योऽप्येवं यो विदधात्यात्ममेव इति काटकोपनिषदि द्वितीयोऽध्यायः तृतीयवल्ली समाप्ता। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः इति काठकोपनिषत् सम्पूर्णा इति कृष्णयजुर्वेदीय शाखान्तर्गत कठोपनिषत् सम्पूर्णा। On such a divine day, it is most important for all of us to remember that the greatest gift that our Pitrus have given is this body directly from their body. Sthula Sharira comes from our Pitrus' own Sthula Sharira. It is imperative that we should remain healthy and do whatever is necessary for us. This is physical wellness. Apart from this, that the Jiva is not Jiva per se, but the Atma and the Sarva Bhutantara. This jnana that is needed, that dharma, artha, kama, apart from that, moksha is also absolutely needed. And for that, Brahma Vidya is the only and highest solution. Meanwhile, mental wellness is also needed, for which we need to practice all our Sanatana Dharma, which gives the Chitta Shuddhi, Chitta Ekagrata, Chitta Nischalata. And all these three are there. Undoubtedly, physically, mentally, spiritually, our well-being is ensured. And our Pitru Devatas have done the greatest and highest research to give us this knowledge of the Vedas, through which we can not only lead a good life here, but also go beyond this life also to be what is eternal. Ajayate, there is no birth. May we realize this great knowledge that our own ancients, our own ancestors, our own Pitru Devatas have lived upon this earth, given us, protected this Veda Dharma, and so we also should live and protect Veda Dharma and also pass it on to our Vamsha, families and incoming generations. Jayanti Amma, is there anything that needs to be added? Once we know that Shravana Masa is where Parvati Parameshwar Vivaha also happens, Divya Masa. That's when
puja is done to Rudra. After that, we have Ganesha in this Bhadrapada Masa. And then we have the Pitru Devatas, which is the Pitru Paksha. And after Pitru Paksha, then comes the divine celebration of Mother in our life. The Ashwina Masa or Ashweja. When we have Sharan Navaratri or Devi Navaratri Utsava. Therefore, we are doing Sharan Navaratri Utsava with great grandeur. 2 times, one in the morning, one in the evening also, with Chandipat, Durga Homa, and all different kinds of pujas, Kanya Puja, etc. one each day. So we welcome each and every one of you to also be present here or come visit, have darshan. Because there's a lot of Upasana Shakti that is there. We do that. And it is imperative that just as we clean ourselves physically and be present, mentally we should try to clean ourselves and gain this great strength. May all of you be blessed. May our Pitru Devatas bless each one of us. And may they bless us that this Dharma Buddhi continue in our Vamsha. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vasishyate. Om Shanti Shanti Shanti. Hari Om Shri Guru Pyo Namaha. Hari Om. Shubham Bhuyat. Thank you, Swamiji. Hari Om. Hari Om. Thanks Swami Raghuveeranandji for such a wonderful puja on this auspicious Mahalaya Amavasya. And we also thank every donor who has offered this opportunity and offered for your Pitrus and their Uttamagati. Let us all meet in our Navaratri. Hari Om. Hari Om. Hari Om. Thank you. Dhanyavad Swamiji. Be grateful, Swamiji. Thank you. Hari Om Swamiji, Dhanyavadaha. Hari Om Swamiji, Dhanyavadam. Hari Om Swamiji, Dhanyavadam. Hari Om Swamiji, Dhanyavadaha. Hari Om Swamiji, Dhanyavadam. Hari Om Swamiji, Dhanyavadam. Jai Gurukulam, Jai Charan. Hari Om. Hari Om. Shubham Bhuyat. Om. Hari Om everyone. I am ending.